ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 35 पाठः गतपाठः प्रवृत्तः। अस्मिन् 35 पाठे तत्र सर्वादौ तावत् वयं सूत्रं पठितवन्तः इजादेश्च गुरुमतो नृच्छः इति। लिट् लकारविषये इदं सूत्रं भवति। तत्र सूत्रस्य अर्थः अस्माभिः दृष्टः। इजादेश्च गुरुमतः अनृच्छः नैव इजादिः यः गुरुमान् धातुः इजादिः यः धातुः गुरुमान् अनृच्छत्यन्यः क्षन्तव्यः गुरुमान् ऋच्छत्यन्यः ततः आम् स्यात् लिटि इति सूत्रस्य अर्थः दृष्टः। किञ्च अस्माभिः यः धातुः स्वीकृतः वर्तते सः तु अस्ति एव अजादिः एध इति इजादिः। किञ्च गुरुमान् अपि अस्ति एव, यतोहि ए इति दीर्घः वर्तते। दीर्घः अस्ति चेत् गुरुसंज्ञकोऽपि स्वयमेव भवति दीर्घञ्च इति सूत्रविधानद्वारा। तदनन्तरं तत्र यः आम् अत्र विहितः सः आम् मित् नास्ति इत्येतदर्थं तत्र उक्तम् आमोमकारस्य नेत्वं तस्य इतसंज्ञा नास्ति। कुतः? आस्कासोरां विधानाज्ञापकात्। तत्र कास् प्रत्ययादाममन्तरे लिटि इत्यनेन अपि च दयायासश्च इत्यनेन च कास् आस् इत्यनयोः आम् विहितः वर्तते। यदि मित् अयं स्यात् तर्हि तु कास् आस् इत्यत्र आकारस्य मिदागमे सति सवर्णदीर्घे च सति कास् आस् इत्येव लभ्येत। एवं खलु? तर्हि तथा यदि तर्हि आम् विधानस्य प्रयोजनं किं? व्यर्थम् इदं कार्यं खलु स्यात् इति चेत् तथा नास्ति। इदं कार्यं व्यर्थं नास्ति। नायम् आगमः अयं प्रत्ययः एव, अयं मित् नास्ति इति आचार्यस्य व्यवहारेण कास् प्रत्ययादाममन्तरे लिट् इत्यनेन ज्ञायते। तदनन्तरम् अस्माभिः तत्र आमः इति सूत्रं पठितम्। आमः इत्यस्य सूत्रस्य अर्थः दृष्टः। आमः परस्य लेर् लुक् स्यात्। नाम आम् इति यः वर्तते तस्मात् परतः यः भवति लिः अथवा ल इति लिटः ल इति तस्य लुक् भवति इति। तत्रैव लिटि परतः अयम् आम् विहितः, अतः आमन्तस्य अस्य अव्ययत्वम् अपि भवति अनव्ययत्वम् अपि भवति इति पक्षद्वयम् अस्माभिः व्याख्यायां श्रुतम्। किञ्च पक्षद्वयेऽपि पदत्वं तु अस्य नापयाति। एधाम् इत्येतावतः आमन्तस्य नाम तत्र सुबुत्पत्तौ सति पदत्वं स्वीक्रियते। तर्हि आमन्तं यत्पदं भवति एधाम् इत्यादिकं, तस्मात् पुनः तत्र अनुप्रयोगः कस्यचित् केषाञ्चन धातूनां क्रियते। स च ते च धातवः लिटपराः प्रयुज्यन्ते। तदर्थं तत्र के धातवः अनुप्रयुज्यन्ते तेषां निर्देशार्थं सूत्रम् अस्माभिः अग्रे आरब्धम्। तत्र सूत्रं गतपाठे आरब्धम् अस्माभिः।
क्रिञ्चानुप्रयुज्यते लिटि इति। सूत्रस्य अस्य तत्र अर्थः दृष्टः यत् आमन्ता लिटपराः कृभ्वस्तयः अनुप्रयुज्यन्ते इति। नाम आमन्तं यद्वर्तते तस्मात् परतः कृभु अस् एतेषां धातूनाम् अनुप्रयोगः भवति, परन्तु तेभ्यः अपि परतः लिट् अपि भवति। नाम लिट् पराः एव एते अनुप्रयुज्यन्ते इति। सम्यक्। तत्र इति सूत्रार्थः अस्माभिः दृष्टः। तत्रापि विशेषेण मूलसूत्रे अनुप्रयुज्यते इति कर्मणि क्रियापदं यद् दृश्यते युजधातोः, तत्र अनु अपि च प्र इति अनयोः द्वयोः उपसर्गयोः पठनस्य अथवा तत्र विधानस्य प्रयोजनं किम्? एवं खलु। तच्च तत्र उक्तं विपर्यासनिवृत्त्यर्थं व्यवहितनिवृत्त्यर्थं च इति वार्तिके इति अयं सिद्धान्तः वार्तिकात् भाष्यात् च ज्ञायते। नाम अनु अपि च प्र इत्यनयोः द्वयोः पठनस्य तत्र प्रयोजनं किञ्चित् वर्तते। तस्मात् पातयां प्रथमम् आस पपात पश्चात् प्रभ्रंशयां यो नहुषञ्चकार, अत्र प्रभ्रंशयाञ्चकार पातयामास इत्यनयोः मध्ये पङ्क्तिद्वये अपि केषाञ्चन अन्येषां पदानां व्यवधानं दृश्यते। तदिदं तु प्रामादिकं लिट्लकारप्रक्रियाविरुद्धं सूत्रकारविरुद्धं च वर्तते। अतः नेदम् आदरणीयम्। एतादृशाः प्रयोगाः तिरस्क्रियन्ते। गतपाठस्य अन्ते अस्माभिः व्याख्यायां पङ्क्तयः इत्थं पठिताः। अनुप्रयुज्यन्त इति प्रशब्दात् अनुशब्दाच्च अव्यवहिताः पश्चात् प्रयुज्यन्ते इत्यर्थः। विपर्यासनिवृत्त्यर्थं व्यवहितनिवृत्त्यर्थं चेति वार्तिकात् भाष्याच्च। एवञ्च तं पातयां प्रथममास पपात पश्चात् प्रभ्रंशयां यो नहुषञ्चकार इत्यादि प्रयोगाः प्रामादिका एव। धातोः आं स्यात् क्रिञ्चानुप्रयुज्यते इत्युक्तः समुच्चयार्थश्चकारः इति एतावान् विषयः अस्माभिः गते पाठे पठितः। मित्राणि, अयं भुवादिप्रकरणस्य 35 पाठः अस्माकं क्रमे सम्पन्नः अभूत्। अधुना तावत् भुवादिप्रकरणस्यास्य 36 पाठः अस्माकं क्रमे तत्र भवति आरब्धः। तत्र अग्रे वयं क्रिञ्चानुप्रयुज्यते लिटि इति सूत्रस्थविचारमादाय एव ग्रन्थे व्याख्यायाञ्च विशिष्टाः सिद्धान्ताः ये उक्ताः वर्तन्ते तान् पठामः। व्याख्याता अग्रे कथयति, ननु क्रियः एव अनुप्रयोगश्रवणात् कथं भ्वस्त्योरपि अनुप्रयोगः। एवं किल। मया गतपाठे अपि तत्र ईषद् इङ्गितं कृतं। तन्नाम प्रकृते क्रिञ्चानुप्रयुज्यते इत्यत्र
क्रिञ् इति यद्वर्तते किल, तेन तत्र डुक्रियकरणे इति धातोः एव ग्रहणं नास्ति। एवं खलु? प्रकृते भू अपि च अस् इत्यनयोः द्वयोः अपि ग्रहणं वर्तते। परन्तु कथम् एवम् अर्थः अत्र ज्ञायते तदेव शङ्क्यते अत्र। ननु क्रियः एव अनुप्रयोगश्रवणात् कथं भ्वस्तयोः अनुप्रयोगः? कृधातोः अनुप्रयोगं कुर्वन्ति एधाम् इत्यनेन सह अथवा तेन आमन्तेन सह। तदा एधाञ्चक्रे एधाञ्चक्राते एधाञ्चक्रिरे इत्यादीनि रूपाणि साधयन्ति, अस्तु, अवगम्यते। परन्तु तत्रैव लिटि एधां बभूव एधां बभूवतुः एधां बभूवुः इत्यादीनि रूपाणि अपि यानि भवन्ति तानि तु कृधातोः अनुप्रयोगे सति नैव लप्स्यन्ते। तेभ्यः धातुभ्यस्तु तत्र कस्य अनुप्रयोगः कर्तव्यः भविष्यति? भू इति धातोः अनुप्रयोगः कर्तव्यः भविष्यति, वा न वा? एवमेव एधामास एधामासतुः एधामासुः इत्यादीनि च रूपाणि यानि साध्यन्ते तेभ्यः नाम तेषां रूपाणां सिद्ध्यर्थं तु अस्भुवि इति धातोः अनुप्रयोगः कर्तव्यः भविष्यति। परन्तु भूधातोः अपि अनुप्रयोगः भवति, अस् धातोः अपि अनुप्रयोगः भवति इति कथं ज्ञायते? अस्य विषयस्य ज्ञानं कथं भवति, वा न वा? यतोहि कृञ्चानुप्रयुज्यते लिटि इत्यत्र कृञ् नाम डुक्रिञ इत्यस्य कृञ् इति एकः एव खलु दृश्यमानः वर्तते। एवं खलु? इत्यत आह नाम अतः कथयति, किं कथयति तद् अधुना अत्र द्रष्टव्यं वर्तते। सम्यक्। आम् प्रत्ययवदित्यादिना मूले पश्यन्तु। आम् प्रत्ययवत् क्रियोऽनुप्रयोगस्य इति सूत्रे क्रियग्रहणसामर्थ्यात् अनुप्रयोगः अन्यस्यापि अस्ति इति ज्ञायते। आदौ पङ्क्तेः सरलम् अर्थं कथयामि, ततः अनन्तरम् अस्माभिः अस्याः पङ्क्तेः विशिष्टार्थे अवतरणीयं भविष्यति। विशिष्टार्थः अत्र ज्ञेयः भविष्यति। समीचीनम्। किं कथयेन आम् प्रत्ययवत् क्रियोऽनुप्रयोगस्य इति अचिरेण अस्माभिः सूत्रं पठिष्यते। प्रथमाध्यायस्य तृतीयपादस्य 63तमं सूत्रम् अचिरेण पठिष्यते। तस्मिन् सूत्रे अपि क्रियग्रहणं कृतं वर्तते। आम् प्रत्ययवत् क्रियोऽनुप्रयोगस्य, एवं खलु? तद् क्रियग्रहणसामर्थ्यात् नाम तस्मिन् सूत्रे क्रियग्रहणं कृतं वर्तते। तद् क्रियग्रहणसामर्थ्यादेव अनुप्रयोगः अन्यस्यापि अस्ति इति ज्ञायते। नाम अन्यस्यापि कस्यचित् धातोः अत्र अनुप्रयोगः वर्तते। क्रिञ्चानुप्रयुज्यते लिटि इत्यत्र क्रियभिन्नः कश्चन अन्यः अपि धातुः अत्र प्रयुज्यते। व्याख्याता कथयति क्रिञ्चानुप्रयुज्यते इत्यत्र क्रियः एकस्य एव अनुप्रयोगविधौ सति आम् प्रत्ययवत् इति सूत्रे अनुप्रयुज्यमानस्य इत्यस्य क्रियः इति विशेषणं व्यर्थं स्यात्। धात्वन्तरस्य अनुप्रयोग अप्रसक्तेः। ततश्च क्रियः इति विशेषणात् अन्यस्यापि अनुप्रयोगः अस्ति इति विज्ञायते इत्यर्थः। इमाः याः व्याख्यायां पङ्क्तयः वर्तन्ते
तासां पङ्क्तीनां सुतरां तावत्पर्यन्तं बोधः न भविष्यति यावत्पर्यन्तं वयम् आम् प्रत्ययवत्क्रियोनुप्रयोगस्य इत्यस्य सामान्येन अर्थं न जानीयाम। अतः प्रकृते यः सिद्धान्तः चर्च्यते तस्य सिद्धान्तस्य अवगमनाय आम् प्रत्ययवत्क्रियोनुप्रयोगस्य इति सूत्रम् आदौ एव सूक्ष्मेक्षिकया अस्माभिः द्रष्टव्यं भवति। नाम तस्य सूत्रार्थः, केवलः सूत्रार्थः सूक्ष्मतया द्रष्टव्यः एव न, सम्यक्तया अवगन्तव्यः अपि। अन्यथा तत्र प्रकृते क्रियः एव न अस्धातोः भूधातोः अस्धातोः चापि अनुप्रयोगः अस्ति इति एष विषयः स्पष्टः न स्यात्। सद्यः पङ्क्तिः तत्र आरब्धः वर्तते मूले, यत् आम् प्रत्ययवत्क्रियोनुप्रयोगस्य इत्यत्र क्रियग्रहणसामर्थ्यात् इदं ज्ञायते। किं ज्ञायते? यत् प्रकृते अनुप्रयोगः कस्यचित् अन्यस्यापि वर्तते। सम्यक्। तर्हि अस्तु, आम् प्रत्ययवत्क्रियोनुप्रयोगस्य इत्यस्य अर्थम् एकवारं दृष्ट्वा गच्छामः। यदि भवन्तः कौमुद्याम् अग्रिमं पुटं पश्यन्ति तर्हि अग्रिमे एव पुटे आम् प्रत्ययवत्क्रियोनुप्रयोगस्य इति सूत्रम् अस्ति। कदाचित् भवतां पुस्तके एकस्मिन्नेव पुटे अपि स्यात्। तत्र सूत्रार्थः उक्तः अस्ति, पश्यन्तु। आम् प्रत्ययो यस्मादिति अतद्गुणसंविज्ञानो बहुव्रीहिः। एतावन्तं विषयं त्यजन्तु, यतोहि अयं सूत्रार्थः नास्ति। सूत्रार्थकरणे सहायकं विवरणम् अस्ति, अतः तत् सद्यः त्यजन्तु। तत् यदा इदं सूत्रं पठिष्यते अस्माभिः तदा एव स्पष्टीकरिष्यामः। समीचीनं। ततः तत्र ततः अग्रे वस्तुतः सूत्रार्थः अस्ति, तत् पश्यन्तु। आम् प्रकृत्या तुल्यम् अनुप्रयुज्यमानात् क्रियः आत्मनेपदं स्यात्। एवं खलु? अत्रापि यः सूत्रार्थः उक्तः तस्य सूत्रार्थस्य अहं सरलीकृत्य बोधम् अथवा सरलतया अयं कृतः सूत्रार्थः अधुना पूर्वम् आरब्धस्य सिद्धान्तस्य अवगमनाय यावान् उपयोगी भवति तावन्तम् उपयोगिनम् अथवा सरलं कृत्वा एतं सूत्रार्थं बोधयामि। उपयोगिनं कृत्वा इति न, उपयोगि तु अस्ति एव, तत्तु ऋषिभिः कृतं वर्तते, परन्तु सरलं कृत्वा वदामि आम् प्रत्ययपदक्रियोनुप्रयोगस्य इत्यस्य अर्थं। सूत्रस्य अर्थः वर्तते, नाम आम् यस्मात् धातोः विहितः। यथा प्रकृते अस्माभिः आम् कस्मात् धातोः विहितः? एधधातोः विहितः। सम्यक्। तर्हि आमन्तात् यः धातुः अनुप्रयुक्तः कृञ्, कः धातुः? कृञ्, डुक्रियकरणे कृञ्। तस्मात् परतः लिटः स्थाने आत्मनेपदसंज्ञकाः लादेशाः एव स्युः इति आम् प्रत्ययपदक्रियोनुप्रयोगस्य इत्यस्य अर्थः वर्तते। एवं
किमर्थमस्य आवश्यकता पतिता सूत्रस्य तदपि शृण्वन्तु अवधानेन। डुक्रियकरणे इति धातुः वर्तते ञित्, कीदृशः ञित्। तदा आत्मगामी यदि फलं भवति तदा आत्मनेपदं भवति, क्रियाफलं यदि परगामी भवति तदा परस्मैपदं भवति इति स्वरितञ्यतः कर्तृभिप्राये क्रियाफले इत्यत्र अस्माभिः पठितम्। एवं किल? तथा चेत् प्रकृते एधां कृ इत्यवस्थायां कृ इत्येतस्मात् लिटः स्थाने परस्मैपदसंज्ञकाः आदेशाः अपि स्युः, आत्मनेपदसंज्ञकाः लादेशाः अपि स्युः। आत्मनेपदसंज्ञकाः लादेशाः भवन्ति तर्हि तु क्लेशो नास्ति, तर्हि तु एधाञ्चक्रे एधाञ्चक्राते एधाञ्चक्रिरे इत्यादीनि रूपाणि लप्स्यन्ते आत्मनेपदे। परन्तु एधाञ्चकार एधाञ्चक्रतुः एधाञ्चक्रुः इत्यादीनि अनिष्टानि रूपाणि अपि स्युः परस्मैपदसंज्ञकानां लादेशानां प्राप्तौ अथवा तत्र विधाने सति। तत्रैव नियमनं क्रियते। तत्र उच्यते क्रियधातोः विषये सः नियमः विशेषेण क्रियते। कः नियमः? नाम एधाम् इति आमन्तात् यदि क्रिय अनुप्रयुक्तः वर्तते तर्हि क्रिय नाम डुक्रियकरणे, तर्हि क्रिय इत्येतस्मात् तत्पदसंज्ञकः लादेशः अथवा तत्पदसंज्ञकाः लादेशाः एव भविष्यन्ति यत्पदी सः धातुः वर्तते यस्मात् धातोः आम् विहितः वर्तते। अवगम्यते? वदामि इतोपि सरलतया। एध धातुः वर्तते, सः किं पदी इति चेत् आत्मनेपदी धातुः अस्ति। सः अनुदात्तङ्गित आत्मनेपदम् अनुदात्तेत् वर्तते। अतः आरब्धाः सन्ति खलु, अनुदात्तेतः 37 इत्युक्त्वा आरम्भः कृतः अस्ति खलु, अनुदात्तेत अस्ति। अतः नाम मूलधातु नाम आम् यस्मात् विहितः सः धातुः आत्मनेपदी वर्तते। अतः अनुप्रयुक्तः यः क्रियधातुः तस्मादपि आत्मनेपदसंज्ञकाः प्रत्ययाः अथवा आत्मनेपदसंज्ञकाः लादेशाः एव भवेयुः इति नियमः क्रियते। केन? आम् प्रत्ययवत् क्रियोनुप्रयोगस्य इत्यनेन। यत्र तु आम् प्रत्ययः यस्मात् विहितः सः धातुः परस्मैपदी, उदाहरणाय इदि परमैश्वर्ये इन्दि, इन्द इन्द नुमागमे सति सोऽपि धातुः गुरुमान्, अपि च तत्र इजादिः च भवति। तस्मात् यः अनुप्रयुक्तः क्रियधातुः सः तु उभयपदी भवति ङित्वात् इति चेत् किं पद तस्मात् परतः लिटः स्थाने किं संज्ञकः लादेशः स्यात् इति चेत् परस्मैपदसंज्ञकः लादेशः एव भवति। कुतः? यतोहि प्रकृते आम् यस्मात् विहितः सः धातुः इन्द अथवा इदि परमेश्वर्ये नुमागमानन्तरम् इन्द इति भवति, सः परस्मैपदी धातुः अस्ति। अतः एवं खलु। अतः आम् प्रत्ययवत् क्रियोनुप्रयोगस्य इत्येव कथयति यत् तत्र आमन्तात् यदि क्रियं विधीयते तर्हि तस्य उभयपदत्वम् इति न, परन्तु आम् यस्मात् विहितः वर्तते। एवं खलु। आम् यस्मात् विहितः वर्तते सः यत् संज्ञकं लादेशम्
अपेक्षते तत्संज्ञकं लादेशम् एव अनुप्रयुक्तात् क्रियः धातोः अपि लिटः स्थाने भवतु। अतः एधाञ्चक्रे इत्यादिषु नाम आत्मनेपदसंज्ञकाः प्रत्ययाः एव भवन्ति। इन्दाञ्चकार इन्दाञ्चक्रतु इन्दाञ्चक्रुः इत्यत्र परस्मैपदसंज्ञकाः प्रत्ययाः एव भवन्ति। तादृशं स्थलं तु द्रष्टव्यं यस्मिन् स्थले तत्र यस्मात् आम् विहितः भवति सः तु उभयपदी नास्ति किल, एवं खलु। यदि सः उभयपदी तर्हि अनुप्रयुक्तात् क्रिय इति धातोः अपि पदद्वयम् अपि सम्भवेत् इत्येतस्मिन् विषये कदाचित् अग्रे चर्चा भवेत्, आगच्छेत्। तादृशं स्थलं नापि आगच्छेत् द्रक्ष्यामः। सद्यः यदि तादृशी जिज्ञासा जायमाना अस्ति बुद्धौ, तर्हि तां जिज्ञासाम् एकत्र स्थापयामः। अस्तु, तर्हि सद्यः पुनः तत्रैव गन्तव्यमस्ति अस्माभिः। एतावान् विषयः यदि श्रुतः अस्माभिः तर्हि आम् प्रत्ययपदक्रियोनुप्रयोगस्य इत्यस्य सूत्रस्य अर्थस्य अवगमनाय क्लेशो न भविष्यति अग्रे, इतोपि सरलता एव भविष्यति यदि अधुना एतावद् विवरणम् अवधानेन अत्र श्रुतं तर्हि। अस्तु, तर्हि अत्र उच्यते, पुनः तां पङ्क्तिं प्रति आगच्छामः। मूले आम् प्रत्ययपदक्रियोनुप्रयोगस्य इति सूत्रे क्रियग्रहणसामर्थ्यात् अनुप्रयोगः अन्यस्यापि इति ज्ञायते। नाम भोः, पूर्वपक्षिणः कृते उच्यते, यदि क्रिञ्चानुप्रयुज्यते लिटि इत्यत्र आमन्तात् केवलः डुक्रियकरणे इति एकः एव धातुः प्रयोक्तव्यः, क्रिय इति तावदेव इति यदि अभविष्यत् तर्हि तत्र आम् प्रत्ययपदक्रियोनुप्रयोगस्य इत्यत्र क्रियग्रहणस्य अपेक्षा एव का, व्यर्थं खलु। आम् प्रत्ययवत् आम् यस्मात् विहितः तस्मात् क्रिय इति एकस्य एव धातोः अनुप्रयोगः भवति, स च कः, क्रिय इत्येव खलु। यदि तत्र क्रिया एव विवक्षितः अस्ति तर्हि तत्र नाम क्व इजादेश्च गुरुमुदो क्षन्तव्य क्रिञ्चानुप्रयुज्यते लिटि इत्यत्र, तर्हि तु विषयः स्पष्टः अस्ति। कः नाम अनुप्रयोगः चेत् कस्य भवति, क्रियः एव, तत्र अन्यः धातुरेव नास्ति। तथा चेत् आम् प्रत्ययपदक्रियोनुप्रयोगस्य इत्यत्र क्रियग्रहणस्य का स्पष्टता, तदपेक्षया आम् प्रत्ययवदनुप्रयोगस्य इति सूत्रं वक्तव्यम्। यतोहि तत्र क्रिया अनुप्रयुक्तः वर्तते, स च डुक्रियकरण इति एकमेव वर्तते। तत्र तु भू नास्ति, अस् नास्ति, एवं खलु। तर्हि किमर्थम् अत्र क्रिया इति पठित्वा, आम् प्रत्ययवद् इत्यत्र क्रिया इति पठित्वा गौरवं किमर्थं कुर्यात्, एवं किल। वृथा कार्यं सूत्रार्थः किमर्थं कुर्यात् इति चेत् क्रियाग्रहण आम् प्रत्ययपदक्रियोनुप्रयोगस्य इत्यत्र क्रियाग्रहणेन एव ज्ञायते यत् क्रिञ्चानुप्रयुज्यते लिटि इत्यनेन सूत्रेण अनुप्रयोगः केवलस्य क्रिय इति धातोः एव न क्रियते, परन्तु तत्र अनुप्रयोगः भू अपि च अस् इत्यनयोः धात्वोः अपि अस्ति। यद्यपि एतावत् श्रुत्वा शङ्का तु तथैव अस्ति, एतावता एतत्तु वयम् अङ्गीकुर्मः, यदस्तु आम् प्रत्ययपदक्रियोनुप्रयोगस्य इत्यत्र क्रियाग्रहणं व्यर्थं, यतोहि अनुप्रयोगः अन्यथा केवलस्य क्रियः एव भवति स्म। परन्तु भवान् एवं कथं वा वक्तुं शक्नोति यत् भूधातोः अस् धातोः अपि अनुप्रयोगो भवति। किं क्रिञ्चानुप्रयुज्यते लिटि इत्यत्र क्रिञ् इत्यत्र भूधातुः अथवा अस् धातुः अपि दृश्यमानः अस्ति वा,
दृश्यमानः अस्ति चेत् श्रूयते कुतो न, लिख्यते कुतो न, दृश्यते कुतो न। सम्यक् इमाः जिज्ञासाः यदि सन्ति तासामपि परिहारः भविष्यति। अधुना पुनः व्याख्यातारं गच्छामः। व्याख्यातुः पङ्क्तीः पठामः। यद् अस्माभिः सरलतया वक्तुं यत्तं मन्ये तद् व्याख्यातुः भाषया अपि अस्माकम् अवगतं स्यात्। पश्यन्तु कथयति। क्रिञ्चानुप्रयुज्यते इत्यत्र क्रियः एकस्य एव अनुप्रयोगविधौ सति आम् प्रत्ययवत् सूत्रे अनुप्रयुज्यमानस्य क्रियः इति विशेषणं व्यर्थं स्यात्। आम् प्रत्ययवत् क्रियोनुप्रयोगस्य इत्यत्र अनुप्रयोगस्य क्रियः इति तत्र क्रियः इति विशेषणं क्रियः इति विशेषणं यत् तत्र प्रदत्तं वर्तते तद् व्यर्थं स्यात्। नाम क्रियग्रहणस्य वैयर्थ्यं स्यात्। कुतः कथयति धात्वन्तरस्य अनुप्रयोग अप्रसक्तेः। नाम यदि तत्र क्रिञ्चानुप्रयुज्यते इत्यत्र क्रिय इत्येक एव धातुः अस्ति, अनुप्रयोगः एकस्य एव धातोः भवति। धात्वन्तरस्य नाम अपरस्य कस्यचित् धातोः नाम भू इत्यस्य अस् इत्यस्य च धातोः अनुप्रयोगः एव न भवति तर्हि तत्र क्रियग्रहणं व्यर्थम्। एवं किल कथयति। ततश्च क्रियः इति विशेषणात् अन्यस्यापि अनुप्रयोगः विज्ञायते इत्यर्थः। न आम् प्रत्ययवत् क्रियोनुप्रयोगस्य इत्यत्र क्रियः इति विशेषणदानं यत् कृतं वर्तते तेन अनुप्रयोगः नाम इजादेश्च क्षन्तव्यः। क्रिञ्चानुप्रयुज्यते लिटि इत्यनेन अनुप्रयोगः कस्यचित् अन्यस्यापि धातोः वर्तते इति विज्ञायते तत्र क्रियग्रहणं दृष्ट्वा। सम्यक् इति अर्थः मूले उक्तायाः आम् प्रत्ययवत् क्रियोनुप्रयोगस्य इति सूत्रे क्रियग्रहणसामर्थ्यात् अनुप्रयोगः अन्यस्यापि इति विज्ञायते इत्यस्याः भवति। सम्यक् अग्रे गच्छामः। व्याख्याता कथयति ननु क्रियः अन्यस्यापि अनुप्रयोगः विज्ञायताम्। नाम आम् प्रत्ययवत् क्रियोनुप्रयोगस्य इत्यत्र क्रियग्रहणसामर्थ्यात् अनुप्रयोगः अन्यस्यापि धातोः अथवा द्वयोः धात्वोः वा अथवा केषाञ्चन धातूनां वा भवति। केवलस्य डुक्रियकरणे इति धातोः एव न भवति इत्ययं सिद्धान्तः विज्ञायतां नाम कथयति भुहस्त्योः अपि नाम भू इति धातोः अस् इति धातोः अपि इत्येव कुतः आयातम्। सूत्रार्थे तु उक्तं कृभ्वस्तयः अनुप्रयुज्यन्ते। तत्र भूधातुः अस् धातुः इत्यनयोः द्वयोः धात्वोः अपि अनुप्रयोगः भवति इत्येव तत्र अर्थः कुतः आगच्छति इति जिज्ञासा जायते मानव। कथयति इत्यत आह नाम अतः कथयति। किं कथयति तेनेति एवं खलु मूले उच्यते। तेन कृभ्वस्तियोगे इत्यतः क्रियो द्वितीय इति ञकारेण प्रत्याहाराश्रयणात् कृभ्वस्ति लाभः। आदौ तेनेति इति यदुक्तं तस्यैव अर्थं कथयति व्याख्याता क्रियग्रहणेन इत्यर्थः। नाम क्रियग्रहणसामर्थ्यात् क्व आम् प्रत्ययवत् क्रियोनुप्रयोगस्य इत्यत्र कथयति प्रत्याहाराश्रयणादिति मूले पश्यन्तु। एवं खलु तत्र प्रत्याहाराश्रयः नाम भोः भवता क्रियञ्चानुप्रयुज्यते लिटि इत्यत्र तत्र यः क्रियदृष्टः सः क्रिय इति धातुः नास्ति।
क्रिञ्चानुप्रयुज्यते लिटि इत्यत्र क्रिय इति डुक्रियकरणे इति धातुः नास्ति, परन्तु सः एकः प्रत्याहारः अस्ति। मूले पश्यन्तु। तेन कृभ्वस्तियोगसम्पद्यकर्तृच्विः इत्यतः समग्रं सूत्रम् एवं भवति खलु। कृभ्वस्तियोगसम्पद्यकर्तृच्विः पञ्चमाध्यायः चतुर्थः पादः 50तमं सूत्रं च भवति। भवन्तः स्मरेयुः। तदिदं च सूत्रं यदा अस्माभिः तद्धितेषु पठ्यमानम् आसीत्, अत्रत्यानि सर्वाणि अपि सूत्राणि पठितानि एव खलु, क्रमेण एकत्र एव पठितानि। कृभ्वस्तियोगे सम्पद्यकर्तृच्विः अरुर्मनुश्चक्षुश्चेतसो रहोजसान् लोपश्च विभाषासाधिकार्त्स्ने अभिधौ सम्पदा च तदधीनवचने इत्यादीनि सूत्राणि यदा अस्माभिः तद्धितेषु पठितानि, तत्रापि कृभ्वस्तियोगसम्पद्यकर्तृच्विः इत्यत्र ततश्च अभिधौ सम्पदा च नैव, ततोपि अग्रे तदधीनवचने देयेत्रा च अग्रे किमस्ति? देवमनुष्यपुरुषपुरुमर्त्येभ्यो द्वितीया सप्तम्योर्बहुलम्, एवं खलु। अव्यक्तानुकरणाद्व्यजवरार्थः जनितौडा च ततः क्रियों द्वितीयतृतीयशम्भबीजात् कृशौ एतावत् पर्यन्तम्। क्रियों द्वितीयतृतीयबीजात् इत्यत्र च एवं खलु। 50तमं सूत्रं यद् कृभ्वस्तियोगसम्पद्यकर्तृच्विः अपि च क्रियों द्वितीयतृतीयशम्भबीजात् कृशौ इत्यत्र इति उभयत्रापि, अथवा प्रायः क्रियों द्वितीयतृतीयशम्भबीजात् कृशौ इत्यत्र कश्चन क्रिय इति प्रत्याहारः तिङन्तेषु अस्माभिः पठिष्यते इति मया तत्र काचित् चर्चा कृता आसीत्। भवन्तः स्मरेयुः। संक्षेपेण एव तत्र चर्चा कृता आसीत्, यतोहि तस्य प्रत्याहारस्य तत्र तद्धितेषु प्रयोजनं नास्ति, प्रकृते एव प्रयोजनं वर्तते। प्रकृते नाम तिङन्ते, तत्रापि एधधातोः प्रसङ्गसन्दर्भे, तत्रापि लिटि। सम्यक् न केवल एधधातोः प्रसङ्गेन यत्र यत्र आमः प्रसङ्गः वर्तते, आमन्तात् यत्र यत्र अनुप्रयोगः प्रसङ्गः वर्तते, तत्र तत्र सर्वत्रापि। सम्यक्। तर्हि पश्यन्तु, अत्र मूलं पुनः पश्यन्तु। किं तेन कृभ्वस्तियोगे इत्यतः नाम तदेव भवतां पुरतः अष्टाध्यायी अपि स्यात् इति चिन्तयामि। पञ्चमाध्यायस्य चतुर्थपादस्य 50 सूत्रं कृभ्वस्तियोगे सम्पद्यकर्तृच्विः नाम इत्यत्र यः कृ इति यः पठितः वर्तते, एवं खलु। इत्यतः क्रियों द्वितीयतृतीयशम्भबीजात् कृशौ इति खलु सूत्रम्, 58 सूत्रं। तत्र यः क्रियः इति प्रथममेव यत् प्रथममेव पदं वर्तते क्रियः, तत्र यत् प्रातिपदिकं क्रिय इति तस्य च यः ञकारः इति, तेन ञकारेण अपि च कृभ्वस्तियोगसम्पद्यकर्तृच्विः इत्यत्र कृ इत्यतः च आरभ्य, नाम अत्र आदिः प्रत्याहारस्य अस्य आद्यः वर्णः भवति कृभ्वस्तियोग इति सूत्रे कृ। क्रियों द्वितीयतृतीयशम्भबीजात् कृशौ इत्यत्र च क्रियः यः वर्तते कृ, क्षन्तव्यः, अत्र च क्रियः यः वर्तते ञ। कृभ्वस्ति इत्यत्र विद्यमानः कृ, क्रियों द्वितीय इत्यादि सूत्रे विद्यमानः ञ, आभ्यां द्वाभ्यां कृ इत्यनेन ञ इत्यनेन च प्रत्याहारः अत्र साध्यते। तदेव मूले अत्र तदेव उच्यमानं वर्तते। क्रियों द्वितीये इति ञकारेण प्रत्याहाराश्रयणात् कृभ्वस्तिलाभः, एवं खलु। तर्हि पश्यन्तु, कृ भू अस् इति धातुत्रयन्तु कृभ्वस्तियोगसम्पद्यकर्तृच्विः इत्यत्र एव वर्तते। वा न वा? कृ भू अस् एतेषामेव च अनुप्रयोगः कर्तव्यः वर्तते, एवं खलु। अत्रैव नाम एषु सूत्रेषु अन्योपि एकः धातुः वर्तते, अभिधौ सम्पदा च, सम्पद् इति धातुः।
चतुर्थः धातुः अपि येषु सूत्रेषु नाम अस्मिन् प्रत्याहारे अयं चतुर्थोऽपि धातुः अन्तर्भवति इति, परन्तु सः अनुप्रयोगसन्दर्भे न स्वीक्रियते अथवा अनुप्रयोगार्थं सः न स्वीक्रियते। नाम अस्मिन् प्रत्याहारे यानि सूत्राणि नाम अत्र वर्तन्ते अस्य प्रत्याहारस्य मध्ये, तत्र धातूनां परिगणनसन्दर्भे चत्वारः धातवः वस्तुतः अन्तर्भवन्ति। कृभु अस् इति एते त्रयः धातवस्तु कृभुस्थियोगसम्पद्यकर्तृच्विः इत्यत्र एव वर्तन्ते, परन्तु अभिविधौ सम्पदा च इत्यत्र चतुर्थोऽपि धातुः वर्तते। सम्पद् सः अनुप्रयोगाय न स्वीक्रियते, तत्यज्यते, तद्विषये अग्रे वक्ष्यते। कथं त्यज्यते, किमर्थं त्यज्यते। त्रय एव धातवः अत्र परिगण्यन्ते अस्मिन् प्रत्याहारे। सम्यक्। लाघवार्थमेव एषा युक्तिः, तावदेव। एवं किल। अतः तत्र एवं ज्ञायते यत् प्रकृते क्रियति प्रत्याहारः वर्तते, प्रत्याहारे च अस्मिन् त्रयः धातवः वर्तन्ते। अष्टाध्याय्यां च पञ्चमाध्यायस्य चतुर्थे पादे अयं प्रत्याहारः आश्रितः वर्तते, स्वीकृतः वर्तते, ततः सङ्कल्यते इति भावः। समीचीनम्। ततः व्याख्याता कथयति, एतच्च भाष्ये स्पष्टं, नाम एवं प्रत्याहारः निर्मीयते इति अस्य ग्रन्थकारस्य कल्पना नास्ति। एषा युक्तिः अथवा एषा सूक्ष्मा सूत्रकारस्य दृष्टिः तत्र भाष्यकृता अस्माकं कृते प्रदत्ता वर्तते, अथवा तस्य चिन्तनम् अस्माकं कृते भाष्यकारेण सरलीकृत्य उपस्थापितं वर्तते इति भावः। सम्यक्। कथयति अग्रे, ननु अनुप्रयुज्यमानानां कृभस्तीनाम् आं प्रकृतिभूतानां च कथम् अन्वयः। एवं किल। अग्रिमः नाम एतावान् विषयः सम्यक् अवगतश्चेत् अग्रिमः यः अत्र विषयः वर्तते सोऽपि मुख्यः विषयः वर्तते। अतः क्रमशः अस्ति तस्यापि श्रवणस्य तत्र अपेक्षा। यतोहि सम्पद इति धातोः ग्रहणं कुतः न भवति इति यदि अस्माभिः तत्र ज्ञेयं स्यात्, तर्हि अग्रे यः विषयः अधुना अस्ति उच्यमानः तस्य अवगमनं नितान्तम् अपेक्षितमस्ति। अस्तु, पुनः श्रूयतां। ननु अनुप्रयुज्यमानानां कृभस्तीनां नाम येषाम् अनुप्रयोगः क्रियमाणः वर्तते। कृभु अस् इति त्रयाणाम् अनुप्रयोगः भवति इति अस्माभिः अधुनैव सिद्धान्तेन यज्ञातं, नाम क्रियप्रत्याहारः आश्रीयते, अष्टाध्याय्यामेव सः प्रत्याहारः भवति। तत्र चत्वारः धातवः यद्यपि, परन्तु त्रयः एव गृह्यन्ते। चतुर्थः सम्पद्धातुः कुतः न गृह्यते तद्विषये तु वक्ष्यते, परन्तु अत्र उच्यते अनुप्रयुज्यमानानां कृभस्तीनां नाम कृभु अस् अस् धातोः ष्टिपानिर्देशः कृतः वर्तते अस्ति इति, अतः तत्र भ्रमः मास्तु। कथयति, कृभस्तीनाम् आं प्रकृतिभूतानां च, आं प्रकृतिभूताः धातवः केचन, यथा अस्माकं सविधे सद्यः एधाम् इति वर्तते। एवं खलु, एधधातोः आम् इति विहितः, तर्हि एध इति धातुः इदानीम् आं प्रकृतिः अथवा आं प्रकृतिकः वर्तते। आम् इत्यस्य प्रकृतिः, आमः प्रकृतिः यः सः आं प्रकृतिकः अथवा आं प्रकृतिः। कथयति, ननु अनुप्रयुज्यमानानाम्, अनुप्रयुज्यमानः के, कृभु अस्, कृभस्तीनाम् एव खलु, नाम कृभस्तयः एव खलु ते के अनुप्रयुज्यमानः। आं प्रकृतिभूतानां च नाम एधधातुः यतः आं प्रकृतिः वर्तते, नाम आमः प्रकृतिः वर्तते।
कथम् अन्वयः नाम तयोः सम्बन्धः कथं, भेदेन सम्बन्धो वा अभेदेन सम्बन्धो वा, भेदान्वयो वा अभेदान्वयो वा, एवं खलु। नाम अत्र एधधातुः पूर्वं प्रयुक्तः, तदनन्तरं कृ भू अस् एते त्रयः धातवः प्रयुज्यन्ते, तर्हि एकस्मात् एव प्रकृते लिटः क्रियापदात् एधां चक्रे एधां बभूव एधाम् आस इत्येतेषु धातुद्वयस्य श्रवणेन एधां चक्रे एध कृ धातुद्वयमस्ति खलु अस्मिन् समग्रे अपि क्रियापदे, लिटः क्रियापदे। एधां बभूव इत्यत्रापि एध भू इति धातुद्वयमस्ति, एधामास इत्यत्रापि एध अस् इति धातुद्वयमस्ति। सम्यक्। तर्हि प्रकृते एषु रूपेषु यद्धातुद्वयं वर्तते तद्धातुद्वये मिथः अन्वयः कीदृशः नाम सम्बन्धः कीदृशः, भेदेन सम्बन्धो वा अभेदेन सम्बन्धो वा नाम अत्र भेदेन सम्बन्धः वा अभेदेन सम्बन्धो वा इति कथं ज्ञेयं चेत् द्वाभ्यामपि धातुभ्यां यदि एकः एव अर्थः प्रकटीक्रियते तर्हि तु अभेदेन सम्बन्धः, यदि विपरीतार्थः प्रकटीक्रियते तर्हि भेदेन सम्बन्धः। प्रकृते च भेदसम्बन्धः नापेक्षितः, अभेदसम्बन्धः एव अपेक्षितः, परन्तु कथं सः अभेदसम्बन्धः इति अग्रे वक्तव्यं वर्तते। कथयति कथम् अन्वयः नाम सम्बन्धः कथम्, अन्वयो नाम सम्बन्धः इत्यत आह नाम अतः कथयति, किं कथयति तदस्ति द्रष्टव्यम्। कथयति तेषाम् इत्यारभ्य अभेदेन अन्वयः इत्यन्तेन नाम मूले इत्थं कथयन्नस्ति इति भावः। मूले तेषाम् इत्यतः या पङ्क्तिः आरब्धा वर्तते अभेदेन अन्वयः इत्येतावत्पर्यन्तम् अत्र अन्वयविषये विचारः क्रियमाणः अस्ति, एवं खलु। पश्यन्तु मूले किम् उक्तं तर्हि तत् पठित्वा आगच्छामः। कथयति तेषां नाम कृभस्तीनां नाम कृधातु भूधातु अस्धातुश्च क्रियासामान्यवाचित्वात्, एवं खलु। नाम क्रियासामान्यवाचकत्वं वर्तते, एवं खलु। आं प्रकृतीनां वाचित्वात् अर्थात् विशेषवाचकत्वात् तदर्थयोः अभेदेन अन्वयः। अस्य पङ्क्तेः आदौ अहं सरलार्थं कथयामि, ततः परं व्याख्यायामपि अवतरिष्यामः। नाम तेषां केषां कृभु अस् एतेषां त्रयाणां क्रियासामान्यवाचित्वात् नाम क्रियासामान्यवाचकत्वम् अस्ति एतेषां। सामान्यां यां काञ्चिदपि क्रियां कथयन्ति, भवति नाम करोति, किं करोति, एवं खलु। एधनं करोति, वर्धनं करोति, भोजनं करोति, क्रीडनं करोति, डयनं करोति, नाम केनापि सह धातुना सह धातोः अर्थम् अनुसरोति कृधातुः। कस्यचिदपि धातोः अर्थं स्वीकरोति कृधातुः नाम क्रियासामान्यवाचकत्वम् अस्ति। करोति, किं करोति, तदर्थं तत्र विशिष्टा काचित् अन्या क्रिया अपेक्षिता भवति। क्रीडनं करोति, लेखनं करोति, पठनं करोति, एधनं करोति, एधधातोः एधनं। कथयति तेषां नाम कृभु अस् एवं भूधातोः अपि किं भवति, पठनं भवति, लेखनं भवति, क्रीडनं भवति। भवति इत्यनेन तत्तद् नाम विशिष्टा क्रियाया तत्र सन्दर्भानुसारेण अस्माभिः आनीयते, प्रयुज्यते वा वाक्ये, तस्यैव अर्थं कथयति। किं भवति इति क्रियापदमपि एवम् अस्ति। किम् अस्ति, एधनम् अस्ति, वर्धनम् अस्ति, भोजनम् अस्ति, क्रीडनम् अस्ति, धावनम् अस्ति,
अस् धातुः तेन तया विशिष्टया क्रियया युक्तः यदा भवति तदा विशिष्टा क्रिया या भवति तां विशिष्टां क्रियामेव स्फुरयति। एवं खलु। अतः कृ भू अस् एतेषां तु त्रयाणां सामान्यक्रियावाचकत्वं वर्तते। तदेव कथयन् सामान्यक्रियावाचित्वात्। अग्रे कथयति आं प्रकृतीनां विशेषवाचित्वात्। नाम आं याभ्यः प्रकृतिभ्यः विधीयते विधास्यते वा यथा प्रकृते। एधाम् इत्यत्र प्रत्ययः कः? आम्। प्रकृतिः का? एध्। प्रकृतिः का? एध्। एवं किल। अतः विशेषवाचकत्वं वर्तते एध् इत्यस्य। कथयति तदर्थयोः। नाम तत्र विशेष नाम आं प्रकृतयः ये धातवः वर्तन्ते तेषां यः अर्थः, अथवा आं प्रकृतिः यः धातुः वर्तते तस्य यः अर्थः, अर्थात् एधाम् इत्यत्र एध् धातोः यः अर्थः, अनुप्रयुज्यमानस्य कृ भू अस् इत्येतेषां च यः अर्थः, तयोः अभेदेन अन्वयः वर्तते। कुतः? यतोहि एधनं खादनं क्रीडनम् इत्यादीनां विशिष्टक्रियाणां यः अर्थः वर्तते तेन अर्थेन सह सामान्यक्रियायाः, एवं खलु, करणं भवनम् इत्यस्याः सामान्यायाः क्रियायाः अभेदः भवति। भेदः नास्ति। भेदः तदा भवति स्म यदि भू अस् कृ अथवा कृ भू अस् इति एध धातोः अर्थं नानुसरेत्, अथवा तस्य विशिष्टस्य अर्थस्य स्वकीयेन सामान्येन अर्थेन बोधं न कारयेत्। विरुद्धार्थः अन्यः एव अर्थः यदि भवति स्म तदा भेदेन अन्वयः भवति स्म। अतः प्रकृते अभेदेन अन्वयः वर्तते। सम्यक् व्याख्याता कथयति अभेदेन अन्वय इत्यन्तेन कथयति सामान्यविशेषयोः अभेदान्वयस्य न्याय्यत्वात् इति भावः। नाम न्यायः वर्तते। सामान्यविशेषयोः मध्ये सर्वदापि अभेदेन अन्वयः भवति। यदि विशेषः अस्ति अन्योपि विशेषः वर्तते तर्हि तु निश्चयेन तत्र भेदः भवति। सामान्यविशेषयोरेव भेदः अभेदो भवति सर्वदापि। विशेषस्य विशेषेण सह सर्वदा अभेदः एव भवति। कथयति क्रियः इव भ्वस्त्योः अपि, नाम भू अपि च अस् इत्यनयोः अपि क्रियासामान्यवाचित्वात्, नाम क्रियासामान्यवाचकत्वमेव वर्तते। तच्च मया विविधैः उदाहरणैः बोधितम्। धातूनाम् अनेकार्थत्वात् इति ज्ञेयम्। धातूनाम् अनेकार्थत्वं भवति। अतः अनयोः द्वयोः अपि धात्वोः क्रिया सामान्यवाचकत्वं वर्तते। यद्यपि भूधातोः अन्योपि अर्थः भवितुम् अर्हति, पठितश्च अस्माभिः पूर्वम् अन्यः अर्थः, परन्तु एकः अर्थः तस्य तादृशोऽपि वर्तते, सत्ता परकः अर्थः यः सामान्यतया परिगण्यते। एवमेव अस् इति धातोः यश्च तत्र विशेषक्रियया सह अभेदान्वयस्थापनाय पर्याप्तः भवति। सम्यक्। तर्हि अभेदेन अन्वयः एव अत्र ज्ञेयः। एधाञ्चक्रे एधां बभूव एधामासे इत्यत्र कृ भू क्री भू अस् इति धातुत्रयस्य अनुप्रयोगद्वारा तत्र भिन्नः एव विशिष्टः अर्थः अथवा विरुद्धार्थः सम्पन्नः भवति इति तु तत्र न शङ्कनीयं। कुतः? यदि त्रयः अपि यदि अनुप्रयुज्यमानाः धातवः सामान्यक्रियावाचकाः वर्तन्ते, अतः विशेषक्रिया
क्रियाभिः सह अभेदं सम्पादयितुम् आसान् तिसृणामपि क्रियाणाम् अथवा त्रयाणामपि अनुप्रयुज्यमानानाम् एतेषां धातूनां पूर्णतया योग्यता वर्तते, विरुद्धार्थो नोत्पद्यते इति भावः, अथवा विपरीतार्थः अथवा भिन्नार्थः नोत्पद्यते इति भावः। सम्यक् इति एतावान् विषयः एकः। अग्रे कथयति, ननु कृभ्वस्तियोगे इदानीम् इतः अग्रे अस्माभिः सः विचारः करणीयः वर्तते, यस्य बीजं किञ्चित् पूर्वं मया अस्माकं मनस्सु उत्पादितमासीत्, यत् चतुर्थः अपि धातुः अस्मिन् प्रत्याहारे तत्र अष्टाध्याय्यां दृश्यते, सम्पद् इति। तस्यापि अनुप्रयोगः प्रत्याहारे तस्यापि अन्तर्भावः अस्ति, अतः तस्यापि अनुप्रयोगः अत्र कुतो न भवति, तद्विषये इदानीं चिन्तनम् अग्रे कर्तव्यं वर्तते। तदेव च कथयति, ननु इत्यतः आरभ्य अवलोकनीयं। ननु कृभ्वस्तियोगे इत्यस्य, नाम कृभ्वस्तियोगे सम्पद्यकर्तृच्विः इत्यस्य क्रियों द्वितीयतृतीयशम्भबीजात् कृशौ इति सूत्रं खलु पठितम्। इत्यस्य च सूत्रस्य मध्ये तत्र अष्टाध्याय्याम् इत्यर्थः। अभिविधौ सम्पदा च इति पठितं, मया स्मारितमासीत् खलु सूत्रम्, एवं किल। कथयति, एवञ्च क्रियप्रत्याहारे सम्पदोऽपि कुतो न ग्रहणं, नाम सम्पद् इति धातुः अस्ति, धातुपाठे पठितः, अष्टाध्याय्याञ्च क्रियप्रत्याहारेऽपि चर्चितः, क्रियप्रत्याहारे अस्य अन्तर्भावः भवति, अतः सम्पदः अपि कुतः न ग्रहणं भवति इत्यतः आह, नाम अतः कथयति, किं कथयति, सम्पदिस्त्विति अनन्वितार्थत्वादिति मूले अवलोक्यताम्। सम्पदिस्तु प्रत्याहारे अन्तर्भूतः अपि अनन्वितार्थत्वान्न प्रयुज्यते इति। कोऽर्थः पश्यन्तु, सिद्धस्य वस्तुनः रूपान्तरापत्तिः सम्पदेः अर्थः। एवं खलु, नाम यद्वस्तु सिद्धं वर्तते तस्य रूपान्तरापत्तिः, नाम रूपान्तरस्य प्राप्तिः इति अयम् अर्थः भवति। कस्य धातोः? सम्पद् इति धातोः। कथयति, एधादिधातोः तु आम् प्रकृतिभूतस्य वृद्ध्यादिः अर्थः, न येभ्यः एधादिभ्यः धातुभ्यः आम् इति प्रत्ययः विधेयो वर्तते, एवं खलु। तेषां तु वृद्ध्यादयः अर्थाः भवन्ति। वृद्धिः इति अर्थः, किञ्च सिद्धस्य वस्तुनः रूपान्तरापत्तिः इति अर्थः, उभयोः भेदः वर्तते, भिन्नता वर्तते। सम्पद्धातोः तादृशः अर्थः नास्ति येन सामान्यवाचकत्वम् उपपद्येत, यथा कृधातोः भूधातोः अस्तधातोः च उत्पद्यते, तथा नास्ति अत्र, एवं खलु। तदेव कथयति, तयोः उभयोः अपि विशेषरूपत्वेन सामान्यविशेषभावाभावेन, नाम सामान्यविशेषभावः अत्र नास्ति, तस्य अभावः वर्तते। कथयति, अभेदान्वय असम्भवात् इत्यर्थः। अभेदेन अन्वयः वर्तते, अनुप्रयोगः तस्य एव येन भेदेन, नाम अभेदेन अन्वयः वर्तते, येन तु भेदेन अन्वयः वर्तते तस्य अनुप्रयोगो न भवति इति भावः। तर्हि अत्रापि विचारणीयं वर्तते, नाम भेदेन अन्वयः अनुप्रयुज्यमानस्य यदि अस्ति, अनुप्रयुज्यमानेन यदि वर्तते, तर्हि अनुप्रयोगः न भविष्यति। अभेदेन अन्वयः चेदेव अनुप्रयोगः भविष्यति, तत्र किं प्रमाणं, तदपि अग्रे वक्ष्यते। पुनः मूलपङ्क्तौ अत्र समन्वयनं करिष्यते अग्रिमे पाठे। अद्य तावत् एतावत् श्रुत्वा वयम् अग्रिमपाठाय सिद्धाः भवामः, चिन्तनं च कृत्वा।
श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिबन्धोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च भुवादिप्रकरणस्यास्य अस्माकं क्रमे तत्र 37 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।